हरि ओं भद्रङ्करणेऽभिसृणयामदेवाः भद्रं, भद्रं पश्ये माक्षभि यजत्राः स्थिरे रङ्गै तुष्टो वां स्वस्तानोभिर्व्यशेमदेव हृदये यदायुः ओम स्वस्तिन इन्द्रवृध्रवाः स्वस्तेन पूषा विश्ववेदाः स्वस्तेन स्ता रक्षो आरिष्टने मेः स्वस्तेन बृहस्पतिर्दधातु ॐ शान्त्य शान्ति शान्तिः हरि शान्ति। ओ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अव श्रोतारम् अवदातारम् अवदातारम् अवानुचा नमवशिष्टम् अवपश्चात्तात् अव पुरस्तात् अवोत्तरात्तात् अवदक्षिणात् अवचोर्धातात् अवाधरास्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्मं चिन्मयः त्वमानन्दमयस्मं ब्रह्ममया त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वमज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदि दन्त्व तिष्ठति सर्वं जगदि दन्त्वयि लयमेषति सर्वं जगदि दन्त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः यातीतः त्वं देहत्र यातीतः त्वं कालत्र म् मूलाधारस्थितोऽषि नित्यम् त्वम् शक्तित्रयात्मकः त्वा योगिनो